क्लैब्यम् मास्मगमः पार्थ नैतत्त्वय्युपपद्यते। क्षुद्रम् हृदय दौर्बल्यम् त्यक्त्वोत्तिष्ठ परन्तप। ॐ श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता। नवमोऽध्यायः। नवमोऽध्यायः। राजविद्या राजगुह्ययोगः। राजविद्या राजगुह्ययोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। इदं तु ते गुह्यतमम्। इदं तु ते गुह्यतमम्। प्रवक्ष्याम्यनसूयवे। प्रवक्ष्याम्यनसूयवे। ज्ञानं विज्ञानसहितम्। ज्ञानं विज्ञानसहितम्। यज्ञात्वा मोक्ष्यसे शुभात्। यज्ञात्वा मोक्ष्यसे शुभात्। इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे। इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे। ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्। ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्। इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे। ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्। इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे। ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्। राजविद्या राजगुह्यम्। राजविद्या राजगुह्यम्। पवित्रमिदमुत्तमम्। पवित्रमिदमुत्तमम्। प्रत्यक्षावगमं धर्म्यम्। प्रत्यक्षावगमं धर्म्यम्। सुसुखं कर्तुमव्ययम्। सुसुखं कर्तुमव्ययम्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमम्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमम्। प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमम्। प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमम्। प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्दधानाः पुरुषा। अश्रद्दधानाः पुरुषा। धर्मस्यास्य परन्तप। धर्मस्यास्य परन्तप। अप्राप्य मां निवर्तन्ते। अप्राप्य मां निवर्तन्ते। मृत्युसंसारवर्त्मनि। मृत्युसंसारवर्त्मनि। अश्रद्दधानाः पुरुषा धर्मस्यास्य परन्तप। अश्रद्दधानाः पुरुषा धर्मस्यास्य परन्तप। अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि। अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि। अश्रद्दधानाः पुरुषा धर्मस्यास्य परन्तप। अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि। अश्रद्धधानाः पुरुषा धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि। मया ततमिदं सर्वं। मया ततमिदं सर्वं। जगदव्यक्तमूर्तिना। जगदव्यक्तमूर्तिना। मत्स्थानि सर्वभूतानि। मत्स्थानि सर्वभूतानि। न चाहन्तेष्वस्थितः। न चाहन्तेष्वस्थितः। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना। मत्स्थानि सर्वभूतानि न चाहन्तेष्वस्थितः। मत्स्थानि सर्वभूतानि न चाहन्तेष्वस्थितः। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना। मत्स्थानि सर्वभूतानि न चाहन्तेष्वस्थितः। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना। मत्स्थानि सर्वभूतानि न चाहन्तेष्वस्थितः। न च मत्स्थानि भूतानि। न च मत्स्थानि भूतानि। पश्य मे योगमैश्वरम्। पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थो। भूतभृन्न च भूतस्थो। ममात्मा भूतभावनः। ममात्मा भूतभावनः। न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम्। न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थो ममात्मा भूतभावनः। भूतभृन्न च भूतस्थो ममात्मा भूतभावनः। न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थो ममात्मा भूतभावनः। न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थो ममात्मा भूतभावनः। यथाकाशस्थितो नित्यम्। यथाकाशस्थितो नित्यम्। वायुः सर्वत्र गोमहान्। वायुः सर्वत्र गोमहान्। तथा सर्वाणि भूतानि। तथा सर्वाणि भूतानि। मत्स्थानीत्युपधारय। मत्स्थानीत्युपधारय। यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान्। यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान्। तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान्। तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान्। तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय। सर्वभूतानि कौन्तेय। प्रकृतिं यान्ति मामिकाम्। प्रकृतिं यान्ति मामिकाम्। कल्पक्षये पुनस्तानि। कल्पक्षये पुनस्तानि। कल्पादौ विसृजाम्यहम्। कल्पादौ विसृजाम्यहम्। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम्। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम्। कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम्। कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम्। कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य। प्रकृतिं स्वामवष्टभ्य। विसृजामि पुनः पुनः। विसृजामि पुनः पुनः। भूतग्राममिमं कृत्स्नम्। भूतग्राममिमं कृत्स्नम्। अवशं प्रकृतेर्वशात्। अवशं प्रकृतेर्वशात्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः। भूतग्राममिमं कृत्स्नमवशं प्रकृतेर्वशात्। भूतग्राममिमं कृत्स्नमवशं प्रकृतेर्वशात्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः। भूतग्राममिमं कृत्स्नमवशं प्रकृतेर्वशात्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः। भूतग्राममिमं कृत्स्नमवशं प्रकृतेर्वशात्। न च मां तानि कर्माणि। न च मां तानि कर्माणि। निबध्नन्ति धनञ्जय। निबध्नन्ति धनञ्जय। उदासीनवदासीनम्। उदासीनवदासीनम्। असक्तं तेषु कर्मसु। असक्तं तेषु कर्मसु। न च मां तानि कर्माणि निबध्नन्ति धनञ्जय। न च मां तानि कर्माणि निबध्नन्ति धनञ्जय। उदासीनवदासीनमसक्तं तेषु कर्मसु। उदासीनवदासीनमसक्तं तेषु कर्मसु। न च मां तानि कर्माणि निबध्नन्ति धनञ्जय। उदासीनवदासीनमसक्तं तेषु कर्मसु। न च मां तानि कर्माणि निबध्नन्ति धनञ्जय। उदासीनवदासीनमसक्तं तेषु कर्मसु। मयाध्यक्षेण प्रकृतिः। मयाध्यक्षेण प्रकृतिः। सूयते सचराचरम्। सूयते सचराचरम्। हेतुनानेन कौन्तेय। हेतुनानेन कौन्तेय। जगद्विपरिवर्तते। जगद्विपरिवर्तते। मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्। मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्। हेतुनानेन कौन्तेय जगद्विपरिवर्तते। हेतुनानेन कौन्तेय जगद्विपरिवर्तते। मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्। हेतुनानेन कौन्तेय जगद्विपरिवर्तते। मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्। हेतुनानेन कौन्तेय जगद्विपरिवर्तते। अवजानन्ति मां मूढा। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्। मानुषीं तनुमाश्रितम्। परं भावमजानन्तो। परं भावमजानन्तो। मम भूतमहेश्वरम्। मम भूतमहेश्वरम्। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्। परं भावमजानन्तो मम भूतमहेश्वरम्। परं भावमजानन्तो मम भूतमहेश्वरम्। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्। परं भावमजानन्तो मम भूतमहेश्वरम्। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्। परं भावमजानन्तो मम भूतमहेश्वरम्। अथ नवमोऽध्यायः। श्रीभगवानुवाच। इदं तु ते गुह्यतमम् प्रवक्ष्याम्यनसूयवे। ज्ञानं विज्ञानसहितम् यज्ञात्वा मोक्ष्यसे शुभाम्। राजविद्या राजगुह्यम् पवित्रमिदमुत्तमम्। प्रत्यक्षावगमम् धर्म्यम् सुसुखम् कर्तुमव्ययम्। अश्रद्दधानाः पुरुषाः धर्मस्यास्य परन्तप। अप्राप्य माम् निवर्तन्ते मृत्युसंसारवर्त्मनि। मया ततमिदं सर्वम् जगदव्यक्तमूर्तिना। मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः। न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थः ममात्मा भूतभावनः। यथाकाशस्थितो नित्यम् वायुः सर्वत्र गोमहान्। तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम्। कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः। भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात्। न च मां तानि कर्माणि निबध्नन्ति धनञ्जय। उदासीनवदासीनम् असक्तं तेषु कर्मसु। मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्। हेतुनानेन कौन्तेय जगद्विपरिवर्तते। अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितम्। परं भावमजानन्तः मम भूतमहेश्वरम्।